બેનો એક બાજુ આવી જાઓ, આ સાઈડ આવી જાઓ બેનો, મંદિર બાજુ બેનો આ સાઈડ આવી જાઓ, આ બાજુ બધા ભાઈ આવી જાઓ. હલો ચાલો. યજ્ઞ નારાયણ ભગવાન કી જય. અહીંયા હાથ અડાડીને ઉભા રહ્યો બધા, ભાઈને હાથ લગાવો. ક્ષેત્રપાલ દાદાની જય. ઓમ ऋषिर उवाच सकरादयः सुदगणानि हतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च दिव्यां तुष्टवो प्रणति नम्र शिरोधरांसा वाग्भिप्रहर्ष पुलकोद्गमचारुदेहा दिव्याय जाततमिदं जगदात्मशक्त्या निःशेषदैव गणशक्तिसमूहमूर्त्या अम्बिकामखिलदेवमहर्षि पूज्या पत्यानतास्म विदधातु शुभानिशानः यस्या प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नासाय च शुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेस्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः सताङ्कुलजनप्रभवस्य लज्जा तन्तपन्नतास्म परिपालय देवि विश्वा किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवेद्यमसुरक्षयकारि भूरि चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्नग्नायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्त्वमद्या यस्या समस्तशौर्यदाशमुदीरणेन तृप्तिं व्रजाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनैस्वधा च या मुक्तिहेतुरविचिन्त्य महावृतात्मा मभ्यप्स्यशेषु नियतेन्द्रियतत्त्वसारैः मोक्षार्थभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी सप्तात्मिका सुविमलर्घ्यजुषां निधान मुदगित्थरम्यपदपाठवतां च साम्नां देवित्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री वेदासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागर नौरशृङ्गा कैटभार्यहृदयैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा सत्सहा समबलं परिपूर्णचन्द्र बिम्बानुकारिगणगोत्तमकान्तिकान्ता अत्यद्भुतं प्रहुतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मुदियच्छचाङ्गचतुर्झच्छवियन्न सद्या प्राणान्मुमोच महिस्तद्दवतीव चित्रम् कैर्दिव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि ज्ञातमेतदधुनैव यदस्तमे तन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सिद्ध्यति धर्मभर्गः कन्यास्त एव निवृतात्मज भृत्युदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्म न्यन्त्यादृतः प्रतिदिनं सुकृते कामयेत सोऽस्या अनिरसिता यै कुम्भे दर्भ्योपहन्ति पूर्णा
गर्भिपरापत सुपूर्णा पुनरापत वस्नैव विगृहीतावः एकमूर्जगो शतक्रतो स्वाहा इदं मग्नये वैश्वानराय वसुरुद्रादित्येभ्यः शतक्रते अग्नये अग्नयेच्छिन्नं वशोद्धारान् जुह्यात् हरिः ओम विश्वेश्वरीं जगद्धात्रीं सति संहारकारिणीन्द्रां भगवतीं विष्णु रतूलां देवस प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं षट्कार सवरात्मिका सुधा त्वं संकेतगा मात्रात्मिका स्थिता अर्धमात्रा स्थिता इन्त्या यानुच्चार्य विशेषतः त्वमेव संध्या सावित्री त्वं देवी जन्नी परात्वयि तद्धादेवी त्वं वयेतत् सृज्यते जगत्त्वयेतत् पाल्यते देवी त्वमत्संज्ञेत सर्वदा विसृष्टो सृष्टिरूपात्मकं श्रीरूपा च पालने तथा संहृतिरूपान्ते जगतोऽसि जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासूरी प्रकृते स्वं च सर्वस्य गुणत्रयं भाविनी कान्तरात्रे महारात्रे मोहरात्रे सदारुणा त्वं श्री सोमेश्वरी त्वं दृष्टं बुद्धलक्षणं लज्जा पुष्टि तथा रूपे एवं शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिनी तथा संगिनी कापिनी बाणभूषण गायिका सौम्या शून्यतर शेष सौम्ये विश्वते सुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् वचित् वस्तु सदसद्वाक्यात्मिके तस्य सर्वस्य या शक्ति सात्वं किं सूयसे तदा हेया त्वया जगत्सृष्टा जगत्पात्यति यो जगतः सोऽपि निद्रावसन्नितः कस्मान् स्तोतुं ह्यस्मरः विष्णु शरीरग्रहणमहमीशानमेव च कारितास्ते यतो तस्मां कः स्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावै स्वैरदारदेवी संस्मृता मोहयेतो दुरादर्श अवसरो मधुकैटभो प्रबोधञ्च जगत्स्वामी नियतामच्युतो लघु बोधस्य गृहीतामस्य हन्तु मेधो जत्कर्मणात्यरीरिचं यद्वा न्यूनमिहाकरम् अग्नेष्टस्विष्टकृतविद्वान् स्विष्टघोषोहुतं करोतु स्वाहा नात्र संस्रवः ईशानकोणाद् भस्मम् आदाय आयुखम् जद्देवे घुत्र्यायुखन तन्नो अस्तुत्र्यायुखम बेन तमे गळाમાં તિલક કરો ભસ્મનું ઓકે બીજો બોડીને આપી દે સ્ત્રુ બધાને તિલક કરવા માટે યજમાનને આરતી પ્રગટાવીને આપી દે